श्री गोविंद कथामृतं द्वारकालीला। म्लेच्छस्पर्शे प्राप्य कृष्णो जुगुप्सा तिष्ठन् धावन् वञ्चयन् प्राप चाद्रिम् यत्पादाब्जस्पर्शमात्रेण पूर्वम् शापान्मुक्तिं प्राप विद्याधरोऽपि। श्री रुक्मिणी पत्रम्। श्रीमते सत्यकामाय नमस्ते स्वामिने मम सर्वज्ञाय च ते नाथाय किं विज्ञाप्यमितो मया त्वमेव सत्यसङ्कल्पो मम सङ्कल्पमप्यलम् अपेक्षसे किमर्थं त्वं सर्वसङ्कल्पविद्वरः तापं हरति सर्वेषां त्वद्गुणश्रवणं हरे तनोति तापमत्यन्तं चित्ते भुवनसुन्दराय निरस्तसाम्यातिशयं तथापि सुलभं वरं न कामयेत कन्या व्यूढानाम् अपि कामितम् अतुल्या अमूल्यरत्नं त्वां प्राप्तुं स्वयमुपस्थितं किम् अन्यसाधनैः कृष्णा तथापि सुकृतं कृतं द्रविष्यति ध्रुवं चैद्यः श्रुत्वा शार्ङ्गध्वनिं तव रुक्मी च भग्नसङ्कल्पः जरासन्धो जराकुलः दूतं सम्प्रेक्ष्य च आचार्यं दृढविश्वाससंयुता निवेदयित्वा च आत्मानं निर्भया निर्भरास्म्यहम् गौरी पूजावसाने तु मन्दिरद्वारमागतः निद्राव्य वीरान् अखिलान् वीर्यशुल्कां वृणीष्व माम् इत्थं स्वभागधेयं मां रुक्मिणीं शरणं गता गृह्णीष्व कृपया देव स्वभागमिव केसरी ममानुरूपं त्वां त्यक्त्वा नान्यं पतिमहं वृणे त्वमेव त्वरया देव मत्पाणिग्रहणं कुरु। ताक्षध्वजं दारुकचोदितं रथं वैश्व्यासमारोहयति देवकी सुते भग्नोऽभवत्तक्षणमेव सुस्थिरो मनोरथस्येदि नृपात्मजस्य च हस्तेनानुनयन् विदर्भतनया सानन्दमालोकयन् हुङ्कारेण निमन्त्रयंश्च सहसा सुतोत्तमं दारुकम् टङ्कारेण शरासनस्य च नृपान् विद्रावयन् आगतान् श्रीमान् गच्छति यादवैः परिवृतः शीघ्रं हरिद्वारकाम् कन्याशुल्कं च आत्मना युद्धमेवेति आक्रोशन् एवाचरन् युद्धमेवम् ज्ञात्वा रामं च एकदारव्रतं स्व कन्यां दातुं जाम्बवान् अभ्युपैते सत्राजित् तत्सौररत्नं गृहीत्वा कन्यारत्नं सत्यभामां ददौ च जामातेति प्राप्य कृष्णं च लोके ज्यायानेवं बन्धुवर्गे बभूव महाविष्णवोऽयं पुरा गान्धिनेय पुनः कर्मटत्वं च लेभे किमर्थं जहौ द्वारकां च प्रभेदे च काशीं मुकुन्दं च हित्वा मनिस्तत्र हेतुः
विन्दानुविन्दौ अतिलङ्घ्य तूर्णम् दुर्योधनं चाप्यनुशिक्षितापि गोविन्दमाराधरविन्दनेत्रम् वृत्वा ववन्दे खलु मित्रविन्दा स चास्त्युलूपी भुजगेन्द्रकन्या यया वृतोऽसि स्वयमेव पार्थ कालिन्द्यहं कञ्ज सहाय कन्या कृष्णात् परं कान्तमहं न जाने गोप्तुः सतां कौसलभूपतिश्च गोपालकस्येव हि सप्त गोभिः कृत्वा परीक्षां सहसा विदित्वा गोपालकृष्णं प्रददौ स्वकन्या पैतृष्पसेयसी परिणीय भद्रा बाल्यात् प्रभृत्यात्मनि भक्तियुक्ता पित्रोश्च शुश्रूषणकाङ्क्षयैव प्रीतो भवत्प्रीतिविवर्धनोऽयम् लक्षितैव चरणाब्जलाक्षया लक्ष्मणेव हि चचार लक्ष्मणा लक्ष्मभूत हरिवक्षसि श्रिता लक्ष्मभूत कमलेव वीक्षिता नरकासुरपट्टनमेत्य हरिः निजघान च तं स्वबलेन मुरम् अपि तेन हृता विमुमोच वधूः नरकादपि मोचनमस्य यशः सपदि शिरसि दृष्ट्वा पारिजातस्य वैष्ण्याः प्रणय कलह खिन्नां सान्त्वयन् सत्यभामा विविध युवति भावान् वीक्ष्य हृष्यन्मुरारे भवसि ललितधीरः नायको योषितान् त्वम् सत्राजितं सान्त्वनपूर्वमेव स्यमन्तकं शार्ङ्गधरो ययाचे गोपालरत्नं निददे तुलायां सर्वैश्च रत्नैः सह सत्यभामा क्वचित् यातः कृष्टः पुनरपि गतो ऋक्षसुतया ततः प्रद्युम्नोऽपि स्वयमिह हरन् शम्बरसुता क्वचिन्नीतः पौत्रः पुनरुपगतो बालसुतया यदूनामेवायं कुलविधिरिति प्राह जनता रुद्रं विद्रवयन् विनायकमितः संनाययन्मायया भूतप्रेतपिशाचनाशकुशलः स्कन्दं रणे स्कन्दयन् पुत्रं पाहि ममेति रोदनकरीं युद्धाङ्गने कोटरां दृष्ट्वा तत्क्षणमेव हन्त निदधे चक्रं कृपासागरः लाङ्गूलचालन बलं कलयन् समक्षम् रामस्य लाङ्गलबलं द्विविधो न वेद रामा सहस्रवलितोऽपि च राम नाम्ना कोऽयं द्वितीय इति कोपमनल्पमाप भूकम्पं जनयन् स्वालाङ्गलबलेन आकृष्यतां हस्तिनां हृत्कम्पेन वशङ्गतां सकुतुकं संसान्त्वयन् कौरवान् साम्बं लक्ष्मणया सहैव च रथं च आरोप्य सश्रीधनम् श्रीमान् द्वारवतीम् अवाप भगवान् संकर्षण सत्वरम् साम्ब प्रसादेन हि जाम्बवत्या जातः कुमार खलु साम्ब एषः संहारमूर्तेः ध्रुवमंशजत्वात् तेनैव जातः कुलनाश एव कूपे मग्नं कृकलासं दृष्ट्वोर्धतुं कृतयत्नाः संसार उद्धारण दक्षं कृष्णं तत्राजुहुवुस्ते गोकोटिदानं भुवि पुण्यतीर्थे कृत्वापि नान्या गतिरस्ति नृणां विना मुकुन्दस्य करावलम्बम् अत्रैष राजा नृग एव साक्षी असूयया पौण्ड्रक एष राजा मुकुन्दवेषं नटवद्धानः सारूप्यमेवापततः पुनः किं ब्रह्मात्मबुद्ध्या स्मरतामनन्तम् पादावने जनकरं समुपागतानाम्
आहूय तत्र विनिवेश्य च वासुदेवम् पादावने जनमलं विददे नृपोऽयम् ईर्ष्यावमापदमघोषसुतस्तथापि सदसि परिवदन् शिशुपालः सपदि विनिहतो दिवमाप सहज कलुषतो यदि निन्देत् सकल दिविषदा भयमासीत् नरपति निकरैः निमन्त्रितोऽपि मुनिजन परिषत् समाश्रितोऽपि व्रजजनमवलोक्य दूरतोऽपि विगलित वसनो दधाव शौरिः विना मधुरवंशिकान्दरति पाञ्चजन्यं करे विना शिखिशिखण्डकं शिरसि रत्नमौलिं तथा विना युवति मण्डलं वसति राजपुत्रैरयं मनो यतयति व्रजं वयमपि व्रजेम प्रियम् भैष्म्यापावकमर्चयन् द्विजकुलं च आराधयन् भद्रया गच्छन् शङ्करमन्दिरं सनियमम् श्रीजाम्बवत्या समम् सत्राजित्सुतयक्षकेलिरसिको दिव्यं तथा माधवः पत्नीभिः परिसेवितो विजयते शुद्धान्त मध्ये हरिः तत्त्वज्ञो मुनिमण्डले पुरजने वात्सल्ययुक्तो नृपो धर्मज्ञः सदसि प्रियै विहरणे सानन्दकोलाहलः शुद्धान्ते रसिकोरणे सकलजित् शूरश्च सन्धिप्रियो भक्तेषु इष्टवरः प्रदो विजयते श्रीरुक्मिणी नायकः क्वचित् सकलनागरैः परिवृतस्तथा सञ्चरन् क्वचित् सदसि मन्त्रिभिः जनहितं समालोचयन् क्वचित् युवतिमण्डलं रतिरसैः सदा आनन्दयन् हरिर्जयति रुक्मिणी परिवृढो जगत्पालयन् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा राधिकारमण भक्तकोलाहललाल की जय प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।